श्रीविष्णुसहस्रनामस्तोत्रम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्या पारिषद्या परशदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमगल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनाद् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानामादिभूताय भूपृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरश्चान्दनवं पुनरेवाभ्यभाषद श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्दकं कमर्चन्द प्राप्नुयुर्मानवा शुभं को धर्म सर्वधर्माणां भवदः परमो मदः किञ्जबन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यन् च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मदः यद्भक्त्या पुण्डरीकाक्षं स्तवैरक्षे नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तदा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजं देवकीनन्दन स्रष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकं शाङ्गधन्वगदाधर इत्यस्त्रं रदाङ्गपाणिरक्षोप्य इति नेत्रं त्रिसामासामकसामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां माला क्लुप्तास्तनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्देन पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूपादो यस्य नाभिर्वियदसुरनीलचन्द्रसूर्यौ च नेत्रे कर्णावासा शिरौ दौर्मुखमपि दकनो यस्य वास्तेयमब्धिः अन्धस्तं यस्य विश्वं सुरनरघर घोभोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय
शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सकारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमद्भुतश्याममायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ नमो भगवते वासुदेवाय ॐ विश्वस्मै नमः ओम विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूता निर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्ठस्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्षप्रदर्दनः प्रभुदस्त्रिगुप्ताम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेदा प्रजाभवः अहः संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धि सर्वाधिरच्युतः वृषागपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमना सत्यः समात्मा संविदः समः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्ताणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानु विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्रचतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सखिष्णुर्जगदाधिजः अनखो विजयो जेदा विश्वयोनिः पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघ शुचिरूर्जितः अतीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपो श्रीमान् अमेयात्मा महाधृतत् महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुदभा पद्मनाभः प्रजापतिः अमृत्यो सर्वदृक्सिंहा सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाजस्पतिदुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः अहः संवर्तगो वह्निरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधु जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृत् शुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषाही वृषभो वृष्णो वृषपर्वा वृषोदरः वर्धनो वर्धमानस्य विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा शिपि विष्टप्रकाशनः ओजस्तेजो दुदिधर प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगदस्सेदो सत्यधर्मपराक्रमः भूतभव्यभवन्नादः पवनः पावनो नलः कामः कामकृत्कान्दः कामः कामप्रदप्रभुः युगादिकृत् युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्ट शिष्टेष्टा शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः
अच्युत प्रतिद प्राण प्राणदो वासवानुजः अभानिन्द्रधिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कन्द स्कन्दधरो दुर्यो वरदो वायुवाकनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलश्च दावर्त पद्मी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भः शरीरभृत् महर्दिरुद्धो वृद्धात्मा महाक्षोगरुडध्वजः अदुलश्चरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सखः महीधरो महाभागो वेगवानमिदाशनः उद्भवक्षोभणो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गगनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्ति परमस्पष्टतुष्टः पुष्टः सुभेक्षणः रामो विरामो विरदो मार्गो नेयो नयो नयः वीरः शक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः हृदः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणो प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्रिक्षमक्षामः समीहनः यज्ञ इज्यो महेज्यश्चक्रदुः सत्रं सदाङ्गदिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुखोगः सुखदः सुहृदः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वावनस्वविशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्सी रत्नगर्भोदनेश्वरः धर्मकुद्धर्मकुद्धर्मे सदसक्षरमक्षरम् अभिज्ञादा सहस्रांशुर्विदादाकृतलक्षणः खवस्तिनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमभोमृतभः सोमः पुरुजित्पुरुसत्तमः विनयो जय सत्यसन्धो दाशाकः सत्त्वतां पतिः जीवो विनयिदा साक्षी मुकुन्दो मिदविक्रमः अम्बोनिन्द्रनन्दात्मा महोन्दिशयोन्दकः अजो महार्घः स्वाभाव्यो जिदामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातृविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपदिः त्रिविधृतक्षान्त्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदीं गुह्यो गभीरो गुहनो गुप्तचक्रगदाधरः वेदास्वाङ्कोजितकृष्णो द्रः सङ्कर्षणच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा कण्ठपरशु दारुणो द्रविणपदः दिवस्पृट्सर्वदृग्व्यासो वाजस्परिदयो निजः त्रिसामासामगः साम निर्वाणं भेषकं भिषकं सन्न्यासकृत्यमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृतात्मा संक्षेत्ताक्षेमकृत्यवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमदाम्बरः श्रीधश्रीश श्रीनिवासा श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेया श्रीमान् लोकत्रयाश्रयः स्वच्छस्वङ्गशदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्न सर्वदक्षक्षूरनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोगशोगनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रत्यक्तोमिदविक्रमः कालनेमिनिः वीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिखाहरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपु विष्णु वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोरगः महाक्रतुर्महायज्वा महायज्ञो महाकविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोदारणप्रियः पूर्णपूरैदा पुण्यपुण्यकीर्तिनिरामयः मनोजवस्तीर्थकरो वसुरेदा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गदी सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठा सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो दबराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः
ఏగో నైగ సభ కాకిం యత్తత్పదమనుత్తమం లోకబంధుర్లోకనాథో మాధవో భక్తవత్సలః సువర్ణవన్నో హేమాంగో వరాంగచ్చంగదాంగదీం వీరకాభిషమశూన్యో కృదాశీరచలంజలః అమానీ మానదో మాన్యో లోకస్వామేతి లోకధృత్ సుమేధామేధజోధన్య సత్యమేధాధరాధరః తేజో వృషోదుదిధరः సర్వశస్త్రభృతాంబరః ప్రగ్రహో నిగ్రహో వ్యంగో నైగశృంగో గదాగ్రజः చతుర్మూర్తిర్చతుర్బాహో చతుర్వ్యూహశ్చతుర్గదిः చతురాత్మా చతుర్భావత్ చతుర్వేద విదేదపాద్ समावर्तो निवृतात्मा दुर्जयो दुरिधिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारङ्गः सुदन्दुस्तन्दुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजः सनशृङ्गी जयन्दः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाक्रतो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशोमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभसुहृदसिद्धश्चत्रुजिच्चत्रुतापनः नैग्रोदोदुम्बरश्वत्तच्छाणूनान्द्रनिषूदनः सहस्राक्षी सप्तजिह्वा सप्तैदा सप्तवाहनः अमूर्तिरनखो भयकृद्भयनाशनः अनुर्बृहत्कृशस्थूलो गुणभिन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रवणक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दैमिदातमः अपराजितः सर्वसखो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्कोः प्रियकृत्प्रीतिवर्धनः विहाय सद्गतिर्ज्योति सुरुजुत्पिदविबुभुः रविर्विरोचनः सूर्य रविसविता रविरोचनः अनन्दोकुतबुद्भोक्ता सुगतो नैकचोग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनात् सनत्तनतमः कपिलः कपिरप्ययः स्वस्ति कृस्वस्ति स्वस्ति बुत् स्वस्ति दक्षिणः अरौद्रौ कुण्डली चक्री विक्रमूर्जितशासनः शब्दाधिका शब्दसखा शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमा वीदभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरकरक्षणः सन्दो जीवनपर्यवस्थितः आनन्दरूपो नन्दश्रीजितवन्युर्भयापहः चतुरश्रोगवीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुजिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दादा पुष्पहास प्रजागरः ऊर्ध्वगः सप्तदाचार प्राणद प्रणवप्रणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिकः भुर्भुवः स्वस्तरस्तारः सविता प्रपितामहः यज्ञो यज्ञपरित्यज्ञो यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यग्नि यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यह्यगुह्य अन्न अन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवगी नन्दन स्रष्टाक्षिदीश पावनाशनः शङ्खबृन्नन्दगी चक्री शाङ्गधन्वागदाधरः रदाङ्गपाणिरक्षोभ्यः सर्वप्रकरणायुध ॐ नम इति वनमाली गदी शङ्की शङ्की चक्री चनन्दगी श्रीमन्नारायणो विष्णुर्वासुदेव अभरीक्षतु वनमाली गदी शङ्की शङ्की चक्री चनन्दगी श्रीमन्नारायणो विष्णुर्वासुदेव अभरीक्षतु वनमाली गदी शङ्की शङ्की चक्री चनन्दगी श्रीमन्नारायणो विष्णुर्वासुदेव अभरीक्षतु श्रीवासुदेव अभरीक्षतु ॐ नम इति इदीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्या नाम शेषेण प्रकीर्तितं य इदं शृणुया नित्यं यश्चाभिपरिकीर्तयेत् नाशुभं प्राप्नुया किञ्चित् सौमूत्रे हजमानवः वेदान्तगो ब्राह्मणः स्वाक्षत्रियो विजयी भवेत् वैश्योधनसमृद्धस्य क्षूत्रसुखममाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान् यः सदोथाय शुचिगत्कदमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं याधि प्राधान्यमेव च अचलां श्रेय प्राप्नोति श्रेय प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्थो मुच्यते रोगात् बन्धो मुच्येद बन्धनात् भयान् मुच्येद भीदस्तु मुच्येदापन्न आपदः दुर्गानत्तितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवः परायणः सर्वपापविशुद्धात्मा यादि ब्रह्म सनातनं न वासुदेव भक्तानाम शुभं विद्यते क्वचित् जन्म मृत्युञ्जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयाना श्रद्धा भक्तिसमन्वितः
युज्येतात्मसुकक्षान्ति श्रीधृतिस्मृतिकृतिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौसचन्द्रार्कनक्षत्रं कं दिशो दुर्महो दधिः वासुदेवस्य वीर्येण विदृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य चरचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजोबलं धृतिः वासुदेवात्मनज्ञाः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारप्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तदा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोक्यान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं फडेते इच्छत्पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगदप्रभुमव्ययं भजन्ति ये पुष्कराक्षं नदे यान्ति पराभवं नदे यान्ति पराभव ॐ नमः इति श्री अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनरुक्तानां त्रादा भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुतयेव न संशयः स्तुतयेव न संशय ॐ नमः इति श्रीव्यास उवाच वासनाद्वासुदेवस्य वासेदम्भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति श्रीपार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठितैर्पण्डितैर्नित्यं स्तोतुमिच्छाम्यहं प्रभो श्री ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीरामनामवरानन ॐ नमः इति श्रीब्रह्म उवाच नमोस्तनन्दाय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमो नमः इति श्री संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशायश्च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे आर्ताविशन्नाशितलातपीता कोरेषु च व्याधिशो वर्तमानाः सत्कृत्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियर्व्या बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि ॐ नमो भगवते वासुदेवाय।